ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः। ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः। ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः। जय गुरुदेव दत्ता। नमो गुरवे वासुदेवाय। अथ श्रीदशावतारस्तोत्रपद्यम्। धरणी नौकावितमनुरेकाधीश्वरस्तत्त्वं ह्यसि शङ्खासुरः योनिजमोहाखाधिः सत्त्वं ह्यसि शान्तैकमठो भो भूत्कमठो यो षठः सत्त्वं ह्यसि यो भूदारोऽपि स भूदारो भूदुदारस्त्वं ह्यसि स्तब्धरोमा भुवदुद्धारे स्तब्धरोमास्त्वं ह्यसि नरसिंहतनुर्हतभक्तजनुः स्वेष्टदः सत्त्वं ह्यसि भज कार्तिहरो दैत्यासुहरो भीहरः सत्त्वं ह्यसि यो व्याजपटुर्बलिमार्षपटुश्चाग्रहीत् सत्त्वं ह्यसि द्वारिबलेर्यस्तिष्ठत्यभयः कीर्तिकृत् सत्त्वं ह्यसि दुर्नृपहन्ता ब्राह्मणगोप्ता स्वाविता सत्त्वं ह्यसि पूरितकामो भार्गवरामो विभ्रमः सत्त्वं ह्यसि सीतारामो भजकारामो वैरिहृत् सत्त्वं ह्यसि एकशरस्त्रीवाग्वरमन्त्री रावणारिस्त्वं ह्यसि षोडशनारी सहस्रभोगी योगीराट् सत्त्वं ह्यसि भूभारहरो हृतसंसारो योष्टमः सत्त्वं ह्यसि अपापविद्धो युवसंशुद्धो बुद्ध एषस्त्वं ह्यसि विठ्ठलनाम्नाय शुभधाम्ना तारकः सत्त्वं ह्यसि कल्किर्भविता दुर्जनहन्ता योऽन्ततः सत्त्वं ह्यसि गन्धर्वस्थो द्विभुजस्वस्थो यो गुरुस्तत्त्वं ह्यसि। इति श्रीपरमहंसपरिव्राजकाचार्यवर्या श्रीवासुदेवानन्दसरस्वती विरचितं श्रीदशावतारस्तोत्रं सम्पूर्णम्। नमो गुरवे वासुदेवाय। जय गुरुदेव दत्ता। ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः।